गणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीपादवल्लभ नरसिंह सरस्वती श्रीगुरुदत्तात्रेयाय नमः। श्रीगणपति सच्चिदानन्द सद्गुरुभ्यो नमः। गणपति गुरुमेकं सच्चिदानन्दरूपं विबुधनिवहसेव्यं योगमार्गाधिरूढं शरणमुपगतानामार्तिसङ्घाद्रिवज्रं मम हृदयनिवासं भक्तिनम्रो नमामि। दत्तात्रेयसमारम्भां नृसिंहादिकमध्यमाम् सच्चिदानन्दपर्यन्तां वन्दे गुरुपरम्पराम्। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। हेमलतगार रामः तामुवाच ततो रामः तामुवाच ततो रामः तामुवाच ततो रामः परुषं जनसंसदि परुषं जनसंसदि परुषं जनसंसदि परुषं जनसंसदि अमृष्यमाणा सा सीता अमृष्यमाणा सा सीता अमृष्यमाणा सा सीता अमृष्यमाणा सा सीता विवेशज्वलनं सती विवेशज्वलनं सती विवेशज्वलनं सती विवेशज्वलनं सती तामुवाच ततो रामः परुषं जनसंसदि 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 अमृष्यमाणा सा सीता विवेशज्वलनं सती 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 तामुवाच ततो रामः परुषं जनसंसदि अमृष्यमाणा सा सीता विवेशज्वलनं सती तामुवाच ततो रामः परुषं जनसंसदि अमृष्यमाणा सा सीता विवेशज्वलनं सती तामुवाच ततो रामः परुषं जनसंसदि अमृष्यमाणा सा सीता विवेशज्वलनं सती तामुवाच ततो रामः परुषं जनसंसदि अमृष्यमाणा सा सीता विवेशज्वलनं सती तामुवाच ततो रामः परुषं जनसंसदि अमृष्यमाणा सा सीता विवेशज्वलनं सती तामुवाच ततो रामः परुषं जनसंसदि अमृष्यमाणा सा सीता विवेशज्वलनं सती तामुवाच ततो रामः परुषं जनसंसदि अमृष्यमाणा सा सीता विवेशज्वलनं सती तामुवाच ततो रामः परुषं जनसंसदि अमृष्यमाणा सा सीता विवेशज्वलनं सती। जय गुरुदत्त। ततोऽग्निवचनात् सीतां ततोऽग्निवचनात् सीता अग्निवचनात् सीता ततोऽग्निवचनात् सीता ज्ञात्वा विगतकल्मषाम् ज्ञात्वा विगतकल्मषाम्
ज्ञात्वा विगतकल्मषान् ज्ञात्वा विगतकल्मषान् बभौ रामः सम्प्रहृष्टः बभौ रामः सम्प्रहृष्टः बभौ रामः सम्प्रहृष्टः बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः पूजितः सर्वदैवतैः पूजितः सर्वदैवतैः पूजितः सर्वदैवतैः ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषाम् ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषाम् ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषाम् ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषाम् ఒక 5 minutes ఓకే बभौ रामः सम्प्रहृष्टः बभौ रामः सम्प्रहृष्टः మాతాజీ లైన్ చెప్పాలండి बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः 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 ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषाम् बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषाम् बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषाम् बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः
ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः. जय गुरुदत्त माताजी. फस्ट पाదంలో कर्मणा तेन महता कर्मणा तेन महता कर्मणा तेन महता त्रैलोक्यं सचराचरं त्रैलोक्यं सचराचरं त्रैलोक्यं सचराचरं त्रैलोक्यं सचराचरम्. सदेवर्षिगणं तुष्टं सदेवर्षिगणं तुष्टं सदेवर्षिगणं तुष्टं सदेवर्षिगणं तुष्टं राघवस्य महात्मनः राघवस्य महात्मनः राघवस्य महात्मनः राघवस्य महात्मनः कर्मणा तेन महता त्रैलोक्यं सचराचरम् कर्मणा तेन महता त्रैलोक्यं सचराचरम् कर्मणा तेन महता त्रैलोक्यं सचराचरम् कर्मणा तेन महता त्रैलोक्यं सचराचरम्. सदेवर्षिगणं तुष्टं राघवस्य महात्मनः सदेवर्षिगणं तुष्टं राघवस्य महात्मनः सदेवर्षिगणं तुष्टं राघवस्य महात्मनः सदेवर्षिगणं तुष्टं राघवस्य महात्मनः कर्मणा तेन महता त्रैलोक्यं सचराचरं सदेवर्षिगणं तुष्टं राघवस्य महात्मनः कर्मणा तेन महता त्रैलोक्यं सचराचरं सदेवर्षिगणं तुष्टं राघवस्य महात्मनः कर्मणा तेन महता त्रैलोक्यं सचराचरं सदेवर्षिगणं तुष्टं राघवस्य महात्मनः कर्मणा तेन महता त्रैलोक्यं सचराचरं सदेवर्षिगणं तुष्टं राघवस्य महात्मनः कर्मणा तेन महता त्रैलोक्यं सचराचरं सदेवर्षिगणं तुष्टं राघवस्य महात्मनः कर्मणा तेन महता
त्रैलोक्यं सचराचरं सदेवर्षिगणं तुष्टं राघवस्य महात्मनः कर्मणा तेन महता त्रैलोक्यं सचराचरं सदेवर्षिगणं तुष्टं राघवस्य महात्मनः कर्मणा तेन महता त्रैलोक्यं सचराचरं सदेवर्षिगणं तुष्टं राघवस्य महात्मनः। जय गौरी। अभिषिच्य च लङ्कायाम् अभिषिच्य च लङ्काया अभिषिच्य च लङ्काया अभिषिच्य च लङ्काया राक्षसेन्द्रं विभीषणम् राक्षसेन्द्रं विभीषणम् राक्षसेन्द्रं विभीषणम् राक्षसेन्द्रं विभीषणम् कृतकृत्यस्तदा रामो कृतकृत्यस्तदा रामो कृतकृत्यस्तदा रामो कृतकृत्यस्तदा रामो विज्वरः विसर्गः पण्डि विज्वरः प्रमुमोदः विज्वरः प्रमुमोदः विज्वरः प्रमुमोदः विज्वरः प्रमुमोदः अभिषिच्य च लङ्कायाम् राक्षसेन्द्रं विभीषणम् अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणम् अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणम् अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणम् कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः अभिषिच्य च लङ्कायाम् राक्षसेन्द्रं विभीषणम् कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणम् कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणम् कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणम् कृतकृत्यस्तदा रामो
विज्वरः प्रमुमोदः अभिषिच्य च लङ्कायाम् राक्षसेन्द्रं विभीषणं कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः अभिषिच्य च लङ्कायाम् राक्षसेन्द्रं विभीषणं कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः अभिषिच्य च लङ्कायाम् राक्षसेन्द्रं विभीषणं कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः अभिषिच्य च लङ्कायाम् राक्षसेन्द्रं विभीषणं कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः अभिषिच्य च लङ्कायाम् राक्षसेन्द्रं विभीषणं कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः। जय गुरुदत्त माताजी। देवताभ्यो वरं प्राप्य देवताभ्यो वरं प्राप्य देवताभ्यो वरं प्राप्य देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् समुत्थाप्य च वानरान् समुत्थाप्य च वानरान् समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः अयोध्यां प्रस्थितो रामः अयोध्यां प्रस्थितो रामः अयोध्यां प्रस्थितो रामः पुष्पकेण सुहृद्वृतः पुष्पकेण सुहृद्वृतः पुष्पकेण सुहृद्वृतः पुष्पकेण सुहृद्वृतः देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् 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 अयोध्यां प्रस्थितो रामः पुष्पकेण सुहृद्वृतः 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 देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेण सुहृद्वृतः देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेण सुहृद्वृतः देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेण सुहृद्वृतः देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेण सुहृद्वृतः देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेण सुहृद्वृतः देवताभ्यो वरं प्राप्य
समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेण सुहृद्वृतः देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेण सुहृद्वृतः देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेण सुहृद्वृतः। जय गुरुदत्त। भरद्वाजाश्रमं गत्वा भरद्वाजाश्रमं गत्वा भरद्वाजाश्रमं गत्वा भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः रामः सत्यपराक्रमः रामः सत्यपराक्रमः रामः सत्यपराक्रमः भरतस्यान्तिकं रामो भरतस्यान्तिकं रामो भरतस्यान्तिकं रामो भरतस्यान्तिकं रामो हनुमन्तं व्यसर्जयत् हनुमन्तं व्यसर्जयत् हनुमन्तं व्यसर्जयत् हनुमन्तं व्यसर्जयत् भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः भरतस्यान्तिकं रामो हनुमन्तं व्यसर्जयत् भरतस्यान्तिकं रामो हनुमन्तं व्यसर्जयत् भरतस्यान्तिकं रामो हनुमन्तं व्यसर्जयत् भरतस्यान्तिकं रामो हनुमन्तं व्यसर्जयत् भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः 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 भरतस्यान्तिकं रामो हनुमन्तं व्यसर्जयत्। जय गुरुदत्त माताजी।
पुनराख्यायिकां जल्पन् पुनराख्यायिकां जल्पन् पुनराख्यायिकां जल्पन् पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सः सुग्रीवसहितश्च सः सुग्रीवसहितश्च सः सुग्रीवसहितश्च सः पुष्पकं तत्समारुह्य पुष्पकं तत्समारुह्य पुष्पकं तत्समारुह्य पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा नन्दिग्रामं ययौ तदा नन्दिग्रामं ययौ तदा नन्दिग्रामं ययौ तदा पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सः पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सः पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सः पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सः पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा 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 पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सः पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सः पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सः पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सः पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सः पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सः पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सः पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सः पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सः पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा जय गुरुदेव नन्दिग्रामे जटाहित्वा नन्दिग्रामे जटाहित्वा नन्दिग्रामे जटाहित्वा नन्दिग्रामे जटाहित्वा भ्रातृभिः सहितो नघः भ्रातृभिः सहितो नखः भ्रातृभिः सहितो नखः भ्रातृभिः सहितो नखः रामः सीतामनुपेत्य
रामः रामस्सीतामनुप्राप्य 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 राज्यं पुनरवाप्तवान् राज्यं पुनरवाप्तवान् राज्यं पुनरवाप्तवान् राज्यं पुनरवाप्तवान् नन्दिग्रामे जटाहित्वा भ्रातृभिः सहितो नघः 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 रामः सीतामनुप्राप्य राज्यं पुनरवाप्तवान् रामः सीतामनुप्राप्य राज्यं पुनरवाप्तवान् रामः सीतामनुप्राप्य राज्यं पुनरवाप्तवान् रामः सीतामनुप्राप्य राज्यं पुनरवाप्तवान्